श्रीपरमात्मने नमः श्रीमद्भगवद्गीता अतः द्वादशोऽध्यायः अर्जुन उवाच एवं सततयुक्ताये ये भक्तास्त्वां पर्युपासते ये चाप्यक्षरमव्यक्तन् के योगवित्तमा श्रीभगवानुवाच मय्यावेश्यमनो ये मान् नित्ययुक्ता उपासते श्रद्धया परयोपेतास्ते मे युक्ता तत मामताः ये त्वक्षरमनिर्देश्यम् अव्यक्तं पर्युपासते सर्वत्र गमचिन्त्यञ्च सन्नियं येन्द्रियग्रामं सर्वत्र समबुद्धयः ते प्राप्नुवन्ति मामेव सर्वभूतहिते रताः क्लेशोदिकतरस्तेषां क्लेशोदिकतरस्तेषाम् अव्यक्तासक्तचेतसाम् अव्यक्ता अव्यक्ता हि गतिर्दुःखन् देहवद्भिरवाप्यते श्रीकृष्णं वन्दे जगद्गुरुं जय श्रीकृष्ण